वै लोका अप्सु प्रतिष्ठिताः इमे वै लोका अप्सु प्रतिष्ठिताः इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ता तद्देशाभ्यनुक्ता अपागुं रसमुदयगुं सन् अपागं रसमुदयगुं सन् सूर्ये शुक्रगुं समाभृतम् सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः अपागं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागुं रसः इमे वै लोका अपागुं रसः ते मुष्मिन्नादित्ये समाभृताः ये मुष्मिन्नादित्ये समाभृताः जानुदग्निमुत्तरवेदीं खात्वा जानदग्निमुत्तरवेदीं खात्वा अपां पूरयित्वा